नमस्कार, संस्कृत भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पूर्व पाठों में हमने लंग लकार में कर्मणि प्रयोग कैसे होता है यह जानकारी प्राप्त की है। इस पाठ में उसी विषय का अनुवर्तन करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवताम सर्वेषां हार्दं स्वागतम्। वयम् पूर्वतन पाठे कर्मणि प्रयोगे लंग लकारे कथम रूपाणि भवन्ति तेषां प्रयोगः कः इति ज्ञातवन्तः। इदानीं तानेव अंशान् पुनः स्मरामः। अत्र स्थितानि वाक्यानि लंग लकारे कर्तरि प्रयोगे उपयुक्तानि सन्ति। भवन्तः कर्मणि प्रयोगे प्रयुज्य एतानि वाक्यानि पुनः पठन्तु। यथा सः शिलाम् अक्षिपत्, तेन शिला अक्षिप्यत, भवान् तात्पर्यम् अजानात्, भवता तात्पर्यम् अज्ञायत, भवता तात्पर्यम् अज्ञायत, भवता तात्पर्यम् अज्ञायत, दुष्टः सज्जनम् अपीडयत्, दुष्टेन सज्जनः अपीडयत, सेवकः भारम् अनयत्, सेवकेन भारः अनयत, गृहस्वामी कष्टम् असहत, गृहस्वामिना कष्टम् असहत, मार्जारः मूषकम् अखादत्, मार्जारेण मूषकः अखादत, कृषकः धेनुम् अपालयत्, कृषकेन धेनुः अपालयत, ग्रामीणाः सस्यानि अपोषयन्, ग्रामीणैः सस्यानि अपोषयन्त, अहं दुरभ्यासम् अत्यजम्, मया दुरभ्यासः अत्यजत, मया दुरभ्यासः अत्यज्यत, मया दुरभ्यासः अत्यज्यत, वयं भित्तिम् अस्पृशाम, अस्माभिः भित्तिः अस्पृश्यत, नैयायिकः सिद्धान्तान् अघोषयत्, नैयायिकेन सिद्धान्ताः अघोषयन्त, कवयः कविताः अलिखन्, कविभिः कविताः अलिख्यन्त, कविभिः कविताः अलिख्यन्त। समीचीनं। भवन्तः सम्यक् एतानि रूपाणि जानन्ति, प्रयोगमपि जानन्ति। इदानीं अन्यमेकम् अभ्यासं कुर्मः। अस्मिन् अभ्यासे क्रियापदं एकवचने बहुवचने च निर्दिष्टम् अस्ति। अतः एतानि वाक्यानि सन्ति, भवन्तः उचितं क्रियापदं संयोज्य एतानि वाक्यानि पुनः वदन्तु। भवान् वदतु। छात्रैः नगराणि, छात्रैः नगराणि दृश्यन्ते, पूजकेन देवः, पूजकेन देवः दृश्यते, मया एतत् गृहं, मया एतत् गृहं दृश्यते, महिलया ग्रामाः, महिलया ग्रामाः दृश्यन्ते, त्वया नाटकानि दृश्यन्ते, मर्कटैः फलं दृश्यते, बालकेन कन्दुकः दृश्यते, भक्तैः भगवन्तः दृश्यन्ते, नैयायिकेन ग्रन्थाः दृश्यन्ते, शिक्षकैः उद्यानानि दृश्यन्ते, पुनः वदतु, शिक्षकैः उद्यानानि दृश्यन्ते,
हंसैः पुष्करिणी हंसैः पुष्करिणी दृश्यते। इदानीं मिलित्वा वदन्तु। गोपालेन गावः गोपालेन गावः दृश्यन्ते। धनिकाभ्यां धनं धनिकाभ्यां धनं दृश्यते। सज्जनैः दुर्जनाः सज्जनैः दुर्जनाः दृश्यन्ते। युवकैः चलच्चित्राणि युवकैः चलच्चित्राणि दृश्यन्ते। भ्रमरैः पुष्पाणि भ्रमरैः पुष्पाणि दृश्यन्ते। अभी तक आपने जो अभ्यास देखा उसमें क्रियापद के योग्य रूपों का उपयोग करके संपूर्ण वाक्य का निर्माण किया गया है। इदानीं अन्यमेकम् अभ्यासं कुर्मः। अत्र वाक्यम् अपूर्णम् अस्ति, पुरतः धातुः निर्दिष्टः अस्ति। भवन्तः तस्य धातोः लङ्लकारे कर्मणि रूपाणि उपयुज्य वाक्यानि पूरयन्तु। भवती आरम्भं करोतु। बालकेन चित्रं दृश् धातुः अस्ति। बालकेन चित्रं अदृश्यत। छात्रेण आसन्दः नी धातुः अस्ति। छात्रेण आसन्दः अनीयत। शिष्येण दक्षिणा दा शिष्येण दक्षिणा अदीयत। मया समाचारः श्रु मया समाचारः अश्रूयत। चोरेण वस्तूनि चुर् चोरेण वस्तूनि अचोर्यन्त। उत्तमम्। अध्यापिकया विषयः ज्ञा अध्यापिकया विषयः अज्ञायत। बालिकया श्लोकः स्मृ बालिकया श्लोकः अस्मर्यत। निरीक्षकेण प्रश्नः पृच्छ निरीक्षकेण प्रश्नः अपृच्छत अपृच्छ्यत। पुनः निरीक्षकेण प्रश्नः अपृच्छ्यत। गोविन्देन माधवः प्रेष गोविन्देन माधवः अप्रेष्यत। उपाध्यायेन वेदाः बुद्ध उपाध्येन वेदाः अबुध्यत। पुनः वदतु। उपाध्यायेन वेदाः अबुध्यत। उपाध्यायेन वेदाः अबुध्यन्त उपाध्यायेन वेदाः अबुध्यन्त। मात्रा पुत्रः तर्ज मात्रा पुत्रः अतर्ज्यत। महोदयेन प्रबन्धाः वच महोदयेन प्रबन्धाः अवाच्यन्त। न महोदयेन प्रबन्धाः औच्यन्त महोदयेन प्रबन्धाः औच्यन्त। समीचीनं। भवन्तः लङ्लकारस्य कर्मणि प्रयोगे बहु निपुणाः सञ्जाताः। इस अभ्यास में आगे दिए गए धातु का कर्मणि लङ्लकार रूप का प्रयोग करने से वाक्य निर्माण किया गया है। इदानीं नूतनम् एकम् अंशं जानीमः। केचन सोपसर्गाः धातवः भवन्ति। धातोः पूर्वं उपसर्गाः संयुक्ताः भवन्ति इति वयं जानीमः एव। सोपसर्गाणां धातूनां लङ्लकाररूपाणि किञ्चित् विशिष्टानि भवन्ति। यथा अध्यगच्छत् अन्वसरत् परिहरत्
एतानि रूपाणि सोपसर्ग धातूनां लंग रूपाणि सन्ति। एतेषां कर्मणि कथं रूपाणि भवन्ति? प्राक्षिपत् प्राक्षिप्यत। अध्यगच्छत् अध्यगम्यत। अन्वसरत् अन्वस्रियत। परिहरत् परिह्रियत। सोपसर्गाः धातवः इति कारणतः अत्र सन्धिः अपि भवति, यथा प्र अक्षिप्यत प्राक्षिप्यत, अधि अगम्यत अध्यगम्यत, अनु अस्रियत अन्वस्रियत, परि अह्रियत परिह्रियत। एवं भिन्नानि रूपाणि किञ्चित् विशिष्टानि अपि भवन्ति। एतेषां वाक्ये प्रयोगः कथं करणीयः इति चिन्तयामः। अहम् इदानीं कानिचन वाक्यानि वदामि, यथा कपिना फलं प्राक्षिप्यत, पंडितेन वेदार्थः अध्यगम्यत, शिष्येण गुरुः अन्वस्रियत, गुरुणा समस्या परिह्रियत। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु। भवती वदतु। कर्मकर्या वस्त्रं प्राक्षाल्यत। भवत्या सम्यक् समचिन्त्यत। सचिवेन कार्यक्रमः व्याक्षिप्यत। शिष्येन भगवान् प्राणम्यत। माता पुत्रः पर्यपाल्यत। मात्रा पुत्रः पर्यपाल्यत। मात्रा पुत्रः पर्यपाल्यत। गुरुणा विषयः पर्यालोच्यत। तेन कार्यक्रमार्थम् अतिथिः समाहूयत। मया नूतनं वस्त्रं प्रादर्श्यत। तेन फलं प्रत्यानीयत। तया कन्दुकः प्राक्षिप्यत। तेन सम्यक् व्यवह्रियत। न, तेन सम्यक् व्यवह्रियत। वदतु। तेन सम्यक् व्यवह्रियत। व्यवाह्रियत। अत्र वि अव अह्रियत इति रूपं भवति। वि अव इति उपसर्गद्वयम् अस्ति, अतः रूपं भवति व्यवाह्रियत इति। एवमेव अङ्ग्यक्रियत स्व्यक्रियत निराक्रियत इति रूपाणि भवन्ति। एतेषां प्रयोगे जागरूकता ओढव्या। यत्र सन्धेः अवसरः अस्ति तत्र सन्धिं कृत्वा एव रूपं करणीयं भवति। उपसर्गसहित धातु में कर्मणि लङ्लकार का रूप कैसे बनता है यह भी आपने देखा है। वयमिदानीम् एकं सुभाषितं शृणुमः।
एव खगो मानी एक एव खगो मानी वने वसति चातकः वने वसति चातकः पिपासितो म्रियते वा पिपासितो म्रियते वा याचते वा पुरंदरं याचते वा पुरंदरं एक एव खगो मानी वने वसति चातकः पिपासितो म्रियते वा याचते वा पुरंदरं याचते वा पुरंदरं सुभाषितस्य अर्थः एवमस्ति खगेषु चातकपक्षी एव श्रेष्ठः यतः सः पिपासितः सन् म्रियेतव तथापि सः महान्तम् इन्द्रमेव याचते न तु सामान्यं जनम् एवमेव अभिमानी याचकः बुभुक्षितः सन् म्रियेत नाम तथापि सः सामान्यं जनं न याचते एव यदि याचितुम् इच्छति महान्तमेव याचते इति अर्थः सुभाषित का अर्थ पक्षियों में चातक पक्षी एक ही श्लाघनीय है क्योंकि चाहे वह पिपासित हो या मरणासन्न हो तथापि इंद्र के सिवाय किसी और से कुछ नहीं मांगता है इसी प्रकार अभिमानी याचक महादानियों के सिवाय अन्य किसी से कुछ नहीं मांगते अहम् इदानीम् एकां कथां वदामि कश्चित् चोरः आसीत् सः चौर्यार्थं राजभवनं प्रविष्टवान् तत्र एकस्मिन् मञ्चे महाराजः शयितवान् आसीत् पार्श्वे महाराज्ञी च आसीत् तयोः परस्परं सम्भाषणं प्रचलति स्म महाराज्ञी पृष्टवती भोः अस्माकं पुत्री विवाहवयस्का सञ्जाता खलु स्मरति भवान् इति तदा महाराजः उक्तवान् किमर्थम् इदानीं त्वरां करोति भवती सर्वमपि काले एव सम्भविष्यति इति उक्तवान् विवाहः युक्ते काले एव भवेत् खलु अतः शीघ्रमेव वरान्वेषणं करणीयम् इति महाराज्ञी उक्तवती तदा महाराजः उक्तवान् भोः चिन्ता मास्तु आवयोः पुत्री बहु सुन्दरी अस्ति तस्याः वरान्वेषणं कष्टकरं न भवति इति तदा महाराज्ञी पृष्टवती भोः वरान्वेषणं तावत् सुलभं किं कुत्र वरः लभ्यते इति तदा महाराजः उक्तवान् नगरस्य समीपे ऋष्याश्रमः अस्ति तत्र केचन ऋषिकुमाराः सन्ति ते विद्यावन्तः धीमन्तः सभ्याः च तेषु एकं चिनुमः पुत्र्याः विवाहं करिष्यामः इति राजा उक्तवान् तत् श्रुत्वा राज्ञी पृष्टवती भोः तेषु सुन्दराः सन्ति वा अहमपि शीघ्रं द्रष्टुमिच्छामि कदा गच्छामः आश्रमम् इति पृष्टवती तदा महाराजः उक्तवान् मम बहूनि राजकार्याणि सन्ति सद्यः एव गमिष्यामः चिन्तां न करोतु भवती इति उक्तवान् एतत् सर्वं चोरः श्रुतवान् सः मनसि चिन्तितवान् यत् अहं शीघ्रमेव
ऋष्याश्रमं गच्छामि, ऋषिकुमारः इव सर्वस्य आचरणं करोमि, तदा राजा आगमिष्यति, मां द्रक्ष्यति, एषः एव मम पुत्र्याः वरः भवतु इति अंगीकरिष्यति। इदानीं चौर्येण किञ्चितेव धनं लभ्यते खलु, भविष्यं कः जानाति? यदि राजपुत्र्याः पतिः अहं भविष्यामि तर्हि एतत् समग्र राज्यम् अपि मम एव भविष्यति इति। एतत् सर्वं निश्चित्य चोरः आश्रमं गतवान्, ऋषिकुमाराः इव आचरणम् आरब्धवान्। आचरणे सहजता भवेत् खलु, अतः सः प्रतिदिनं नदीस्नानं कृतवान्, वेदाध्ययनमपि करोति स्म। एवं ऋषिकुमाराः इव वेदाध्ययनं, पूजनम्, आचरणम् इत्यादिकं सर्वमपि करोति स्म। इदानीं चोरस्य मनः ऋषिजीवने आसक्तम् अभवत्। सप्ताहद्वयम् अतीतं, राजा आश्रमम् आगतवान्, सर्वान् ऋषिकुमारान् परिशीलितवान्। एतं चोरवेषधारिणं ऋषिकुमारम् अपि दृष्टवान्। तं दृष्ट्वा उक्तवान्, भोः आर्य, भवान् मम पुत्र्याः पाणिग्रहणं करोतु इति। तदा चोरः उक्तवान्, पूर्वम् अहम् एतदर्थमेव प्रयत्नं कृतवान्, ऋषिजीवनम् आचरितवान्, किन्तु पञ्चदशदिनानि अत्र वासं कृतवान्। एतेषां ऋषिकुमाराणां सहवासेन सारासारविवेकं प्राप्तवान्। इदानीम् अहं भोगजीवनं न इच्छामि इति। एवं ऋषिकुमाराणां सहवासेन चोरः अपि ऋषिकुमाराः इव निःस्पृहः सञ्जातः। कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः, नमो नमः। नमो नमः। इसी के साथ यह पाठ यही समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद। Thank you.